वीदद्वज्रसाय कसः ओज पुष्यति विश्वामानुषत् साह्या मदा समार्यन्द्वया सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवा देवो मन्युरुणो जातवेदाः मन्युम् विशा एलते मानुषीर्याः पाहि नो मन्यो तपसा सजोषाः अभीः मन्यो तपसस्तवीयान् तपसा युजा विजाहि शत्रून् अमित्रः वृत्रः रस्युः च विश्वावसु याभरात्मन्नः त्वम् हि मन्यो अभिभूत्यो जात्मजम्भोर्भामो अभिमादिषाः विश्वदर्षणिः सहोरिः सह वानस्मास्वोजः प्रदानासुधीः अभागः सन्नभवरेतो अस्मितवक्रत्वादविषस्य प्रदेमः द्वामन्यो अक्रतुर्जीणाहम् स्वातनोर्बालदेयायमेहि अयन्ते अस्म्युपमे ह्यर्वाङ् प्रातिचीनः साहुरे विश्वधायः मन्यो वज्रिन्नभिमावृत्स्वहनावरस्यो मृतवोऽध्यापे अभिप्रेः रक्षिणतो भवामेधा वृत्राणि जङ्घनावभूरि युहोमीते धरुणम् मध्वो अग्राम् भा उपांशु प्रथमापि भावाम् त्वया मन्यो सर्वधा मारुदन्तो हरिषामाणासो धृषिता मारुत्वः ऋग्मेषा आयुधा संशिषानाभिप्रयन्तु नरो अग्निरूपाः अग्निरेव मन्योत्पृषितः साहस्पदेनानीर्नस्सहुरे होत एधि हत्वागशत्रोन्निभाजस्त्वमेध ओजोमिमानोऽभिमृधोऽनुदस्व सहस्वमन्यो अभिभिमादिमस्मे रुदन् मृणन् प्रामृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्द्वारुरुद्रे वशी वशम् नयस एकसत्त्वम् एको बहूनामासि मन्यवेडितो विषम् विषयुधये संशीषाधि अकृत्तरुक्त्वया रुजामयन्द्यमन्तम् घोषम् विजयाय गृह्महे विजेशकृतिन्द्रा इवानवप्रभो अस्माकम् मन्यो अधिपाभावेह प्रियन्ते नाम जहुरे गृणीमसि विद्वातमुत्सैगता आबभूथ आभूत्या सहजा वज्रसाय कसहो बिभर्ष्यभिभूत उत्तारम् कृत्वा नो मन्यो सहमेद्येधि महाधनस्य पुरोहूत संसृजि संसृष्टम् धनाम् भजम् समाकृतमस्मभ्यम् दत्ता वरुणश्च मन्युः भियम् दधाना हृदयेषु शत्राः पराजितासो अपनिलागन्ताम् शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
Oh.